नमस्कार मित्राणि शुभसन्ध्या। काण्ट्राक्ट् हैस्कूल् टीचर् विंशतित्रयोविंशतिनिमित्तं ये खलु सिद्धतां कुर्वन्ति तेषां कृते एव सत्रमिदमस्ति। सम्प्रति चर्चां कुर्मः वयं संस्कृतपेडागोजि विषये एव। कश्चन अत्यन्तं महत्त्वपूर्णभागं भवति सीटेट् निमित्तं भवतु अथवा CST निमित्तं भवतु। एतस्मात् सन्दर्भात् प्रश्नाः तु निश्चयेन आगच्छन्ति एव। अतः अद्य वयं प्रथमदिवसे विंशतिप्रश्नानामेव अभ्यासं कुर्मः, चर्चां कुर्मः। ये नूतनाः सन्ति संस्कृतनियुक्तिसम्पर्कीयसूचनाः प्राप्तुं संस्कृत मीडियम् इति इन्स्टाग्राम् मध्ये प्रविष्टुम् अर्हन्ति। PDF आदिकं प्राप्तुं भवन्तः टेलिग्राम् मध्ये प्रविष्टुम् अर्हन्ति। प्रारम्भं कुर्मः एव। अत्र प्रथमः प्रश्नः अस्ति एव, एकः शिक्षकः अवलोकयति यत् कक्षायाम् एकः शिशुः पठने भाषणे अवबोधने च काठिन्यम् अनुभवति, एतत् लक्षणं भूयात्। एतत् कस्य लक्षणम् अस्ति? एकः छात्रः अस्ति, भवतः चिन्तयन्तु एतादृशः सिचुवेशन् सम्बन्धीयप्रश्नाः एव अधिकाधिकं भवन्ति एव सीटेट् मध्ये। प्रथमवारम् अपि यदा इत्युक्ते CST 2021 मध्ये अपि एतादृशाः प्रश्नाः बहवः आसन् एव। तस्मिन् समये अपि बहवः प्रश्नाः एतस्मात् सन्दर्भात् आसन् एव। 2021 मध्ये बहवः प्रश्नाः एतस्मात् सन्दर्भात् आसन्। अतः अत्यन्तं महत्त्वपूर्णं भवति एव। प्रश्नः अस्ति एव, एकः शिक्षकः अवलोकयति चेत् पश्यति कक्षायाम् एकः शिशुः अस्ति यः पठने किञ्चित् दुर्बलः अस्ति, भाषणे दुर्बलः अस्ति, तस्य सः पठितुं न शक्नोति, सः विषयम् अवगन्तुं न शक्नोति। अतः तस्य अवबोधने इत्युक्ते विषयम् अवगन्तुम् अपि सः काठिन्यम् अनुभवति। एतत् कस्य लक्षणम् अस्ति? गणनवैकल्पिकं, लेखनवैकल्पिकं, करणवैकल्पिकं, पठनवैकल्पिकं। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति एव पठनवैकल्पिकम् इति। भवन्तः उत्तराणि अत्र कामेण्ट् बाक्स् मध्ये लिखन्तु एव। डिस्लेक्सिया इति एव तस्य आङ्ग्लभाषया नाम भवति एव। शिक्षकः किं भवति तत्र पठनसम्पर्की यदि समस्या भवति, सः पठितुं न अर्हति, अतः सः तथैव सम्यक् रूपेण वक्तुमपि न पारयति। यतोहि सः पठने असमर्थः अस्ति, अतः तस्य विषय अवबोधने अपि काठिन्यं भवति। अतः अत्र समीचीनं विकल्पं भवति एव पठनवैकल्पिकम् इति। डिस्लेक्सिया इति भवति एव समीचीनम् उत्तरमेव। एतत् तथैव पश्यन्तु, गणनवैकल्पिकम् इति डिस्काल्कुलिया भवति, गणितसम्पर्कीयसमस्या अस्ति, ग इति लिखामि। लेखनसम्पर्कीय डिस्ग्राफिया, अतः सम्यक् अस्ति अत्र किमेव पठनसम्पर्कीय डिस्लेक्सिया इति। परवर्ती संस्कृतवर्णसम्पर्कात् एव आगच्छति एव प्रश्नः एव। प्रश्नः अत्र अस्ति, ख्यवर्णे संयोजनम् अस्ति। अत्र वर्णः एकः अस्ति ख्यवर्णः। ख्यवर्णस्य ख्यवर्णः केन भावेन निर्मितः भवति इति अत्र प्रश्नं करोति एव। क प्लस् दन्त्यस, क प्लस् मूर्धन्यस, ख प्लस् मूर्धन्यस, क प्लस् तालव्यस। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र किं समीचीनम् उत्तरं भवितुम् अर्हति? ख्य इति वर्णस्य उच्चारणं कथं, क्षम्यतां, नियोजनं कथं भवति, निर्माणं कथं भवति इति प्रश्नं करोति एव। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति, ख्यवर्णस्य निर्माणं भवति क प्लस् स, क अनन्तरं श, एतयोः मेलनेन ख्य इति वर्णस्य निर्माणं भवति। नैकेषु स्थानेषु भवन्ति तद् युक्ताक्षरम् इति नाम कुत्रचित् श्रोतुमपि पारयन्ति। युक्ताक्षरमपि केचन वदन्ति। तादृशाः अपि केचन युक्ताक्षराः सन्ति एव, येषां व्यवहारः प्रायतः एव भवति। ज्ञ इति एकः वर्णः अस्ति, ञ प्लस् ज इति वर्णयोः एव मेलनेन तद् भवति। अतः एतत् सर्वं किञ्चित् अस्माकं स्मरणे स्थापनीयमेव। तद्वदेव अग्रे पश्यामः। प्रसिद्धाः सन्ति केचन, यथा ख्य इति एकः अस्ति युक्ताक्षरः। तद्वदेव अन्य अपरमेकं भवति त्र इति, त युक्त र। तद्वदेव पुनश्च अस्ति ज्ञ इति। एते संस्कृतवर्णमाला मध्ये न सन्ति एव। न तु इमे वर्णाः स्वरवर्णाः सन्ति, न तु व्यञ्जनवर्णाः। व्यञ्जनवर्णयोः युक्तेनैव एतेषां निर्माणं भवति, ख्य त्र ज्ञ। अग्रे गच्छामः तृतीयं प्रश्नं प्रति। तृतीयकक्षायाः विद्यार्थिनाम् अभ्यासपुस्तिका अवलोकनेन क्रमेण केचित् त्रुटयः चिह्निताः अनुभूयन्ते च। ये खलु छात्राः सन्ति, कस्य कक्षायाः इत्युक्ते तृतीयकक्षायाः छात्राः। अभ्यासपुस्तिका अवलोकनक्रमेण यदा अभ्यासपुस्तिकां तेषां वयं पश्यामः, तस्मिन् समये केचित् त्रुटयः चिह्निताः अनुभूयन्ते। तत्र नाम त्रुटयः सन्ति, अशुद्धताः सन्ति इति वयं पश्यामः एव। शिशवः अनवधानेन त्रुटयः कुर्वन्ति, सत्यमस्ति एव। शिशवः त्रुटयः कुर्वन्ति, पुनः कुर्वन्ति, यतः शिक्षकः तं न दण्डयति। एतत् स्मरणे स्थापयतु। दण्डः इति पदं यदि कुत्रचित् आगच्छति
सः विकल्पः कदापि शुद्धं न भवत्येव। दण्डविरोधः अस्ति एव। शिशूनां त्रुटयः स्वाभाविकाः, तेषाम् अवबोधनस्य स्तरस्य द्योतकाः च। अवबोधनम् इत्युक्ते तेषां ज्ञानार्थं यदि कश्चन त्रुटिं न करोति चेत्, त्रुटिः यदि न करोति चेत् तत्र अशुद्धताविषये न ज्ञातुं पारयति। अतः त्रुटिः तेषामेव परिचयः अस्ति। एते त्रुटयः शिक्षकेन क्षन्तव्य, अतः ते शिक्षणदृष्ट्या आधारभूताः। शिक्षणदृष्ट्या आधारभूताः सन्ति, नाम त्रुटयः इति चिन्तयतु शिक्षकः क्षन्तव्य, क्षमा दास्यति, अस्तु चिन्ता नास्ति, त्रुटिं कुर्वन्तु एवं वक्तव्यं वा न। पश्यामः चेत् अत्र समीचीनविकल्पः भवति एव तृतीयविकल्पः। एकमेकं विकल्पं पश्यन्तु किमर्थं तृतीयविकल्पः शुद्धं भवति, अन्यविकल्पाः न भवन्ति। शिशवः अनवधानेन त्रुटयः कुर्वन्ति, सत्यं भवन्ति। अनवधानेन इत्युक्ते न ज्ञात्वा यद्भवति। यथा पश्यन्तु एवं तु सर्वदा न भवति, कदाचित् ज्ञात्वा अपि त्रुटिः भवति, अतः अयं विकल्पः न भवति एव। परवर्ती अस्ति एव त्रुटयः कुर्वन्ति पुनः कुर्वन्ति, दण्डप्रदानम् अस्माकं शिक्षाक्षेत्रे एव नास्ति। चतुर्थविकल्पः शिक्षकेन क्षन्तव्य, एकः छात्रः त्रुटिः करोति यतः शिक्षकः क्षमाप्रदानं करिष्यति, एतदपि न सम्यक्। पुनश्च शिक्षणदृष्ट्या अपि एते आधारभूताः अपि न सन्ति। शिक्षणस्य आधारभूत इत्युक्ते मुख्य उपदेशः यत् त्रुटिः इत्यपि नियमः नास्ति एव। अतः सम्यक् विकल्पः अत्र शिशूनां त्रुटिः तु स्वाभाविकः अस्ति एव, किन्तु तेषाम् अवबोधनं, ते कियत्पर्यन्तम् अवगतवन्तः तं विषयं तदपि ज्ञातव्यम्। एकः छात्रः क इति लेखने अपि तस्य त्रुटिः भवति, एतत् किञ्चित् अवगच्छन्ति एव, अत्यन्तं महत्त्वपूर्णं भवति, बहूनां बोधनम् अपि न भवति। कश्चन छात्रः अस्ति, सः क इति लेखने अपि तस्य अशुद्धता भवति, अतः तस्मै किं क्षमाप्रदानम् अस्माकं करणीयं वा, तेषां स्तरः किमस्ति एतत् द्रष्टव्यं। ते कस्य विषयस्य वयं परीक्षां कुर्मः तदपि द्रष्टव्यम्, अनन्तरं तदनुगुणं वयं व्यवस्थां कुर्मः एव। अतः तृतीयविकल्पः एव सम्यक् भवति। अग्रे पश्यामः। चतुर्थप्रश्नः अस्ति भारतीयकक्षाः बहुभाषिककक्षाः। एतत् बहुभाषिकत्वं ध्यात्वा अधलिखितेषु विकल्पेषु प्राथमिकस्तरस्य बहुभाषिककक्षाविषये किम् उपयुक्तं। पश्यन्तु अत्रापि संशयः नास्ति, अस्माकं भारतीयकक्षा यत् भारतीयशिक्षाव्यवस्था अस्ति तत्तु बहुभाषिका एव भवति एव, अत्र संशयः नास्ति, कस्यापि संशयः न भवेत् एव। यथा भारते एव भिन्नभिन्नभाषाभाषी जनाः अत्र निवसन्ति, अतः विद्यालयस्य भाषा अपि बहुभाषायुक्तं भवति। तदनुगुणम् अधोलिखितेषु किं सम्यक् विकल्पं भवति। शिक्षकेन विद्यार्थीभाषाम् उपेक्षां कृत्वा विद्यालयभाषाम् अवधातव्य। विद्यालयस्य भाषां प्रति एव ध्यानं दास्यति शिक्षकः, छात्रस्य भाषाम् उपेक्षां करिष्यति, एतत् सम्यक् कदापि न। द्वितीयविकल्पः अस्ति गृहभाषया मातृभाषया गृहे वक्तव्यं विद्यालयेन। छात्राणां एवं निर्देशं दद्मः वा, भवन्तः गृहभाषां गृहे व्यवहारं कुर्वन्तु, विद्यालये न कुर्वन्तु, एतदपि असमीचीनं भवति। परवर्ती विकल्पः अस्ति भारते एकभाषिका विद्यालयः भवेयुः, यतस्मिन् विद्यालये भाषाचयनक्रमतः ग्रहीतव्या। एतदपि न सम्यक् भवति। विद्यालये भारते एवम् एकं नियमः आगमिष्यति, विद्यालयछात्राः कासां भाषाणां चयनं करिष्यन्ति, तदर्थं नियमाः भविष्यन्ति वा न, अनेन बहुभाषिकस्य एव महत्त्वं न भविष्यति। कश्चन तमिल्नाडुप्रदेशात् कश्चन छात्रः देहलीं प्रति गच्छति, अथवा अन्य कुत्र हिमाचलप्रदेशं प्रति गच्छति। हिमाचलप्रदेशे तत्रत्य भाषा अस्ति पहाडीभाषा, हिन्दीभाषा। एषः तत्र गत्वा तमिळ्भाषया वार्तालापं करोति, तत्र सर्वकारः नियमः आनयति, नै अत्र तमिळ्भाषया व्यवहारं न करोतु इति, एतत् न सम्यक् एव। शिक्षकः छात्रेषु स्वभाषया अभिव्यक्ते संवादाय उत्साहं वर्धयन्तु। अन्तिमविकल्पः पश्यन्तु, ये छात्राः सन्ति, ये शिक्षकाः सन्ति, ते शिक्षकाः छात्रेषु वक्तव्य स्वभाषया भवन्तः स्वयमेव वक्तुमेव प्रयासं कुर्वन्तु। छात्रे स्वभाषया अभिव्यक्ति प्रदानार्थमपि उत्साहं वर्धयन्ति चेत् तेन एव छात्राणां बहु लाभः भवति। तेन स्वभाषया छात्रव्यवहारं करोति, तेन तस्य लाभः भवति, अन्यभाषा प्रभावः अपि तत्र तथा न भवति। चतुर्थविकल्पः सम्यक् भवति एव। पञ्चमः प्रश्नः अस्ति छात्राणां प्राथमिकस्तरस्य मूल्याङ्कनक्रमे भाषाशिक्षकेन प्रामुख्येन दातव्या। प्राथमिकस्तरस्य मूल्याङ्कनं करोति कश्चन शिक्षकः, एतत् स्मरणे स्थापयन्तु। एकः भाषाशिक्षकरूपेण भवतां किं प्रमुखं बिन्दुः अस्ति। औपचारिकसाप्ताहिकपरीक्षा प्रगतिपत्र आकलनं च। औपचारिकरूपेण भवन्तः कुर्वन्ति साप्ताहिकपरीक्षा, वीक्लि टेस्ट् करोति, पुनश्च प्रगतिपत्र इत्यादिकम् आकलनं करोति, सत्रान्तपरीक्षा करोति, तत्र पुनश्च उद्घोषणां करोति, कः प्रथमवत् कः द्वितीयवत् इत्यादि विषये।
सत्रान्त इत्युक्ते एकस्य सम्पूर्णवर्षस्य इति वक्तुं शक्नुमः वयं। छात्राणां प्रदर्शनविषये सूचनसङ्ग्रहार्थं विविधविधीनां प्रयोगः छात्रेभ्यः अभिभावकैश्चित् तासां सङ्ग्रहः तासाम् आग्रसणं वैविध्यभाषा अभ्यासं च वर्धनाय प्रतिदिवस कक्षाकार्य गृहकार्यपूर्वकं समुपदेशनं कार्यम् इत्युक्ते असैन्मेण्ट् दातव्यं। पश्यन्तु एतेषु सम्यक् विकल्पः किं भवति। परीक्षा प्रगतिपत्रद्वारा छात्रस्य ज्ञानस्य आकलनं कर्तुं न शक्नुमः, अतः प्रथमविकल्पः अशुद्धं भवति। तथैव द्वितीयविकल्पः अपि अस्ति, सत्रान्तपरीक्षां कुर्मः तत्र अन्ते डिक्लेर् कुर्मः कः उत्तमः कः अनुत्तमः, एतदपि न सम्यक्। तृतीयविकल्पः अस्ति छात्राणां प्रदर्शनं, प्राथमिक वदति अतः तस्मिन् स्थाने छात्राः किं कुर्वन्ति, कथं तेषाम् आचरणम् अस्ति, तेषां पोषाकपरिधारणं कथम् अस्ति, वस्त्रधारणं कीदृशम् इत्यादि विषये एव सूचना सङ्ग्रहः करणीयः, तदनुगुणम् एव कार्यं करणीयम्। एतदेव सम्यक् एव भवति एव अत्र तृतीयविकल्पः एव। प्रतिदिनं तेषां कृते गृहकार्यं कक्षाकार्यम् इत्यादि दद्मः चेत् तदपि लाभदायकं न भवति, अतः सम्यक् विकल्पः भवति एव द्वितीयविकल्पः एव, क्षम्यतां तृतीयविकल्पः एव अत्र सम्यक् विकल्पः भवति। परवर्ती प्रश्नं प्रति गच्छामः। प्राथमिकस्तरे मूल्याङ्कनकरणाय अधोलिखितेषु कथनेषु किं समीचीनं। मूल्याङ्कनं प्रति सत्रान्ते करणीयं। प्राथमिकछात्राणां कीदृशं मूल्याङ्कनं भवेत् एव। सत्रान्त इत्युक्ते वर्षस्य अन्तिमे एव करणीयं वा न, प्राथमिक अस्ति अतः मध्ये मध्ये तु भवेत् एव मूल्याङ्कनं, यतोहि आजीवनं प्रचलति एव, तत्र प्रतिमासे कुर्मः चेत् इतोपि वरं भवति, अत्र सत्रान्त इति न सम्यक्। मूल्याङ्कनं राज्याधारितप्रक्रिया भवेत्, सर्वथा राज्येनैव आयोजनीयं। मूल्याङ्कनं छात्राणां प्राथमिकछात्राणां मूल्याङ्कनार्थं राज्यसर्वकारस्य हस्तक्षेपः न समीचीनः। मूल्याङ्कनं विद्यालय आधारितं भवेत्, मूल्याङ्कनं विद्यालय आधारितं भवेत्। अध्यापनस्य अन्तः प्रक्रिया च अस्ति, यतोहि अध्यापनस्य एकः मूल्याङ्कनं पाठ अस्ति, अतः मूल्याङ्कनं विद्यालयस्य आधारेण भवति। यतोहि प्राथमिकविद्यालयः अस्ति, अतः प्राथमिकविद्यालये छात्राणां कृते किं वयं पाठयामः किं न पाठयामः, तेषां कृते किं रोचते, अस्माकं विद्यालयस्य व्यवस्था कीदृशी अस्ति, एतत् सर्वमपि द्रष्टव्यमेव। अतः मूल्याङ्कनं विद्यालय आधारितं भवेत्, यतोहि तत् किमस्ति, अध्ययनम् अध्यापनस्य कश्चन अंशः अस्ति। मूल्याङ्कनं प्रतिवर्षं केवलम् एकवारम् आयोजनीयं। सत्रान्तमिति यथा अस्ति तदेव अस्ति मूल्याङ्कनं प्रतिवर्षस्य एव, अतः चतुर्थविकल्पमपि अशुद्धं भवति एव, चतुर्थविकल्पः अपि अशुद्धं भवति। सम्यक् विकल्पः किम् अस्ति अत्र, तृतीयविकल्पः एव। मूल्याङ्कनं विद्यालय आधारितं भवेत्, यतोहि तद् किमस्ति, अध्यापनस्य अथवा अध्यापनस्य कश्चन अंशः अस्ति एव। परवर्ती सप्तमप्रश्नं प्रति गच्छामः। भाषा अधिगमाय सामग्री प्रबन्धस्य सिद्धान्तेषु एकः सिद्धान्तः अस्ति। भाषा अधिगमाय यत् सामग्री अस्ति तस्य प्रबन्धस्य सिद्धान्तेषु एकः सिद्धान्तः अत्र अस्ति। प्रत्येक आयुवर्गाणां कृते विविधप्रकारः सामग्री चेतव्या, सामग्र्याः वर्गीकरणं समुचितं कर्तव्यं, कीदृशी एव सामग्री चेतव्या तदपि चिन्तनीय, सामग्री अल्पा तथा सीमिता स्यात्। अत्र एतेषु इत्युक्ते उपकरणविषये अत्र प्रश्नं करोति, कीदृश उपकरणम् अस्माकं भवेत् इति। प्रत्येक आयुवर्गाणां कृते विविधप्रकारः सामग्री चेतव्या, भिन्नभिन्नवर्गीयछात्राः सन्ति, अतः तेषां कृते भिन्नभिन्न उपकरणानि सङ्ग्रहं करोति, अनेन बहु धनव्ययं भवति, अतः अयं विकल्पः न भवति एव। सामग्र्याः वर्गीकरणं समुचितं कर्तव्यं, सामग्रीणाम् एव वर्गीकरणं भवेत् एव। यथा भवन्तः लघुबालानां कृते पाठयति, भाषा अस्ति एव, अतः भाषासम्बन्धी किम् अस्ति, अकारान्तपुल्लिङ्ग पाठयति, आकारान्तपुल्लिङ्गशब्दः पाठयति, अतः तदनुगुणं किं करोति, सामग्रीणां वर्गीकरणं करोति। यः सामग्री अथवा या सामग्री लघुबालाः व्यवहारं कुर्वन्ति, ज्येष्ठाः व्यवहारं कुर्वन्ति, अकारान्तः अस्ति दन्तकूर्चस्य नयतु, दर्शयित्वा वदतु दन्तकूर्चः इति, छात्राः अनेन अवगच्छन्ति तत् पुल्लिङ्गशब्दः अस्ति इति। अतः समुचितविकल्पः अत्र किं भवति एव, द्वितीयविकल्पः। कीदृशी एव सामग्री चेतव्या, यथा स्वेच्छया यदि सामग्री चयनं करोति चेत् तदपि लाभदायकं न भवति, अतः अयं विकल्पः अशुद्धमेव। सामग्री अल्पा तथा सीमिता स्यात्, सामग्री यदि लिमिटेड् भवति चेत् छात्राणाम् अधिगमनं न भवति, अतः चतुर्थविकल्पः अपि अशुद्धं भवति। शुद्धविकल्पं किमस्ति, नाम द्वितीयविकल्पः, सामग्रीणां वर्गीकरणं समुचितरूपेण भवेत् एव, यथा संस्कृतभारत्याः एव सम्भाषणशिबिरसमये ये उपकरणानि भवन्ति एव। परवर्ती अस्ति अनुभव इति शब्दे अत्र उपसर्गः किम् अस्ति, भी अनु भू भवः। अत्र अत्यन्तं सरलः प्रश्नः अस्ति एव, अत्र संशयः अपि कस्यचित् न भवेत् एव। अनुभव इति अत्र उपसर्गः किम् अस्ति, अनु उपसर्गः अस्ति, अनु उपसर्गे भूधातु इत्यस्य प्रयोगः भवति, अतः सम्यक् विकल्पः अत्र द्वितीयविकल्पः एव अस्ति एव, अनु इति।
कदाचित् प्रश्नः अपि आगच्छति कति उपसर्गाः सन्ति इति, एतदपि किञ्चित् स्मरणे स्थापनीयं, कति उपसर्गाः सन्ति इत्यपि कदाचित् प्रश्नः भवति एव। अतः उपसर्गाणां नाम पुनश्च संख्या एतत् सर्वेषां स्मरणे भवेत् एव। अतः कदाचित् उपसर्ग इति सन्दर्भे एकं स्वतन्त्रं वीडियो निर्माणं करिष्यामि। उपसर्ग इत्युक्ते किम्, उपसर्गविषये तत्र अष्टाध्यायीमध्ये किम् उल्लिखितम् अस्ति, एतत् सर्वमेव तत्र चर्चां कुर्मः। उपसर्ग इत्यत्र अर्थं भवति धात्वर्थवादते कश्चित् कश्चित् अनुवर्तते। अतः एतस्मिन् विषये अधिकमपि चर्चां न कुर्मः एव। अत्र पाणिनिव्याकरणमपि उल्लिखितः अस्ति, उपसर्गाः क्रियायोगे, उपसर्गाणां प्रयोगः क्रियाणां योगे एव भवति। उपसर्गाणां संख्या यदि पश्यामः चेत् संख्या भवति 22। अत्र स्क्रीन् मध्ये सम्यक् रूपेण लेखनमपि न भवति, अत्र संख्या भवति 22। ते च वर्तन्ते प्र, परा, अप, सम, अनु, अब, नि, स्निर्, दुस्, दुर्, बि, आङ्, नि, अधि, अपि, अति, सु, उत्, अभि, प्रति, परि, उप। एवं प्रकारेण उपसर्गाणां संख्या अस्ति 22 एव। परवर्ती प्रश्नं प्रति गच्छामः। भाषायाः उत्पादिके योग्यतेस्त। भाषार इत्युक्ते भाषायाः उत्पादिके उत्पादनार्थं योग्यताद्वयं किं? पठनं लेखनं, पठनं श्रवणं, भाषणं लेखनं, भाषणं श्रवणं। समीचीनं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। भाषाम् उत्पादनं कुर्वन्ति भवन्तः यत् पठितवन्तः अथवा अधीतवन्तः तदेव भवन्तः कथम् उत्पादनं करिष्यन्ति। उत्पादनम् इति सृष्टिः करिष्यन्ति। भवन्तः मेघदूतविषये जानन्ति, इदानीं मेघदूतविषये वर्णनं करिष्यन्ति, कथं करिष्यन्ति? मेघदूतस्य ज्ञानस्य भवन्तः परिप्रकाशं करिष्यन्ति, केन भावेन करिष्यन्ति? तदर्थं भाषणम् आवश्यकम् अथवा लेखनम् आवश्यकम्। अतः सम्यक् विकल्पः अत्र तृतीयविकल्पः भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। सर्वे शिशवः उत्साहिताः भवन्ति वयस्केन नियोजितैः गतिविधिभिः, शिशुभिः नियोजितैः गतिविधिभिः, तेभ्यः सार्थक्यैः गतिविधिभिः, शिक्षकेभ्यः सार्थक्यै गतिविधिभिः। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। सर्वे शिशवः उत्साहिताः भवन्ति शिशुभिः नियोजितैः गतिविधिभिः। प्रत्यक्षम् उदाहरणं वदामि। अहं यदा विद्यालये पाठयन् आसम् तस्मिन् समये उदाहरणानि मम अहं कदापि कक्षां प्रति अधिक उपकरणं नीत्वा न गच्छामि स्म। यदि कष्टशब्दं भवति चेत् तत्र छात्रद्वारा एव कष्टशब्दस्य एव निवारणं कुर्वन् आसम्। अतः सम्पूर्णकक्षाम् अहं कदापि न दृष्टवान् कस्मिंश्चित् कक्षायां मम छात्राः निरुत्साहिताः सन्ति अथवा आलस्यपरायणाः सन्ति। कारणं शिशुभिः नियोजितम् अहं कृतवान् एव, छात्रान् नियोज्य एव पाठितवान् एव। अतः किं भवति, शिशुभिः नियोजितैः गतिविधिभिः एव कक्षा सर्वदा उत्साहिता एव भवति एव। अतः सम्यक् विकल्पः अत्र भवति द्वितीयविकल्पः एव। परवर्ती प्रश्नं प्रति गच्छामः। अधस्तनेषु किं शब्दकोश उपज्य न क्षिप्यते? उच्चारणपरिष्कार इत्युक्ते शब्दकोशस्य व्यवहारः कुत्र आवश्यकता नास्ति इति वदति। शब्दकोश इत्युक्ते डिक्षनरी अस्ति। उच्चारणपरिष्कार, शब्दावलीपरिष्कार, वर्तनीपरिष्कार, हस्तलेखनपरिष्कार। पश्यामः चेत् अत्र विकल्पद्वयं तु कदापि भवितुं न अर्हति। एकमस्ति पश्यन्तु शब्दावलीपरिष्कार। शब्दावलीपरिष्कारनिमित्तं शब्दकोशस्य आवश्यकता अस्ति, अतः अयं विकल्पः न भवितुम् अर्हति। वर्तनीपरिष्कारनिमित्तमपि शब्दकोशस्य आवश्यकता अस्ति। किन्तु हस्तलेखनम् इत्युक्ते लेखनाय शब्दकोशस्य आवश्यकता तथा न भवति। तद्वदेव उच्चारणनिमित्तमपि शब्दकोशस्य आवश्यकता अस्ति। यथा गुणी, गुणीन् एवं प्रकारेण हर्षै दीर्घै इत्यादि विषये एतत्तु कदाचित् वर्णविषये आगच्छति, तथापि उच्चारणविषये अपि शब्दकोशस्य आवश्यकता भवति एव। किन्तु लेखनस्य अभ्यासनिमित्तं शब्दकोशस्य आवश्यकता न भवति। अतः अयं विकल्पः एव शुद्धं भवति। परवर्ती प्रश्नं प्रति गच्छामः। द्विभाषी छात्राः सामान्यतया एकस्याः भाषायाः सम्भाषणसमये अन्यभाषायाः पदानां प्रयोगं कुर्वन्ति। द्विभाषी इत्युक्ते कश्चन छात्रः अस्ति, सः किं करोति, भाषाद्वयम् एव तस्य पाठनकाले आवश्यकं भवति एव। द्विभाषी छात्रः इत्युक्ते ट्रान्स्लेशन् भूत्वा पाठयामः। यद् इदानीम् अस्माकं अन्यस्थानेषु चलति, विद्यालये अस्माकं शिक्षा द्विभाषाप्रणाली चलति। संस्कृतेन वदामः, अनन्तरं तस्य अनुवादम् ओडियाभाषया वदामः, तदेव अस्ति। द्विभाषी छात्राः सामान्यतया एकस्य भाषायाः सम्भाषणसमये अन्यभाषया पदानां प्रयोगं कुर्वन्ति। एतत् किम् अस्ति इति पश्यामः चेत् एतत् किमस्ति, कूटपरिवर्तनम् इति कोड् स्विचिङ्ग्। स्विच् कुर्मः खलु, यथा फोन् मध्ये अथवा यदि इन्स्टाग्राम् द्वयं भवति अथवा फेस्बुक् ID द्वयं भवति, तत्र दर्शय स्विच् करोतु इति परिवर्तयतु इति कूटपरिवर्तनम्। इदानीं संस्कृतेन वदामः, तदनन्तरं मातृभाषया
यथा वैदेशिकक्षेत्रे वयम् अधिकम् एतत् पश्यामः किं भवति विदेशक्षेत्रे यदि भारतस्य कश्चन तत्र गच्छति तत्र कूड् परिवर्तनं भवति भारतीयः हिन्दीभाषया वदति अथवा तस्य एव अनुवादं कृत्वा सः यदि जापान् मध्ये अस्ति तर्हि जापानीस् लाङ्ग्वेज् मध्ये वदति अथवा आङ्ग्लभाषया वदति तदेव अस्ति एतत् किमस्ति कूटपरिवर्तनम् इति इत्युक्ते कोड् स्विचिङ्ग् भवन्तः एतस्य अधिकाधिकप्रयोगः एव न्यायालयेषु यदि कश्चन अस्ति आङ्ग्लभाषां न जानाति अथवा हिन्दीभाषया वक्तुं न शक्नोति सः सुप्रीं कोर्ट् गतवान् तदर्थं किं भवति कोड् स्विचिङ्ग् व्यवस्था भवति एव परवर्ती प्रश्नं प्रति गच्छामः भाषाशिक्षा एतावत् कार्यं दद्यात् यत् जुग्मे समूहे करणीयं यतः भाषाशिक्षकः समूहे एकं कार्यं किमर्थं ददाति इति प्रश्नं करोति एव समूहे कार्यप्रदानस्य कः उद्देश्यः अस्ति समूहकार्ये बालाः अविलम्बेन स्वकार्यं समाप्तिं कुर्वन्ति यदि ग्रूप् मध्ये कार्यं दद्मः छात्राः शीघ्रं समाप्तुं कुर्वन्ति कश्चन समीचीनविषयः अहमपि स्वयम् अनुभवी अस्मि इदं शिक्षाकार्यं न्यूनं करोति यतः समूहशिक्षणेन तुलनया प्रतिबालान् अवधानं कठिनम् एतदपि सत्यमस्ति अशुद्धम् अस्ति इति न वदामि समूहरूपेण यदि कार्यं दद्मः कस्मिन् समये छात्राः कीदृशं कार्यं कुर्वन्ति ततः वयम् आकलनं कर्तुं शक्नुमः एव यतोहि प्रत्येकबालं यदि भिन्नभिन्नरूपेण अहं स्वयं वदामि प्रारम्भिकसमये यदा अहं विद्यालये आसन् तस्मिन् समये अहं संस्कृत प्रोजेक्ट् दत्तवान् व्यक्तिगतरूपेण सर्वेषां छात्राणां कृते तेषां छात्राणां प्रकल्पं स्वीकृत्य तस्य संशोधनं बहु कष्टकरम् आसीत् अनन्तरं विभागानुसारं दत्तवान् समूहं लघु लघु समूहं कृत्वा दत्तवान् यस्मात् स्थानात् 50 प्रकल्पः आगच्छति स्म तस्मात् स्थानात् इदानीं अहं 5 प्रकल्पान् स्वीकृतवान् इदानीं मम कृते अपि सरलम् अभवत् अतः अयं विकल्पः अपि भवति किन्तु शिक्षणदृष्ट्या एतद् सम्यक् नास्ति शिक्षकस्य कार्यं भवति एव सर्वेषां प्रति एव ध्यानं दातव्यम् एतादृशस्य उद्देश्यस्य बालाः परस्परं शिक्ष्यन्ते सहयोगं तु कुर्वन्ति अन्तिमम् एतत् सम्यक् इतोपि सम्यक् भवति यदि समूहेन भवन्तः किमपि कार्यं प्रदानं कुर्वन्ति तत्र छात्राः किं कुर्वन्ति एकः अन्यस्य सहायतां करोति छात्रद्वारा किं भवति शिक्षाग्रहणकार्यम् अधिकं चलति सहयोगद्वारा शिक्षाग्रहणम् अधिकं भवति तेषां मध्ये अधिक अङ्कप्राप्ते प्रतिस्पर्धा वर्धन्ते एतत् न भवति समूहे ते तथा न चिन्तयन्ति अन्यसमूहात् वयं कथम् अधिक अङ्कान् प्राप्नुमः तत् चिन्तयन्ति न तु समूहे मध्ये ये छात्राः सन्ति तेषां मध्ये अङ्कस्पर्धा अधिकं भवति अतः अयं विकल्पः न भवति सर्वेषु विकल्पेषु यदि पश्यामः चेत् सर्वोत्तमविकल्पः तृतीयविकल्पः एव छात्राः मिलित्वा यदा कार्यं कुर्वन्ति शिक्षाग्रहणं भवति शिक्षाप्रदानं भवति एतदेव उद्देश्यम् अस्ति एव परवर्ती अस्ति एव वकारस्य उच्चारणस्थानं किम् इति अत्यन्तमहत्त्वपूर्णः प्रश्नः अस्ति एव यतोहि उच्चारणसन्दर्भात् तु प्रश्नः एव न्यूनातिन्यूनम् एकम् अथवा द्वयं तु भवति एव अतः एतदपि अस्माकं ध्याने स्थापनीयमेव वकारस्य उच्चारणं किं तुल्यस्य प्रयत्ने इति सन्दर्भात् एव प्रश्नाः भवन्ति अधिकाधिकं वयं दृष्टवन्तः तुल्यस्य प्रयत्नात् यदि प्रश्नः आगच्छति चेत् एतादृशाः प्रश्नाः पृच्छन्ति एव वर्णानाम् उच्चारणविषये एव अतः एतत् किञ्चित् वयं चर्चामपि कुर्मः एव वकारस्य उच्चारणस्थानं किं कण्ठोष्ठः ओष्ठः दन्तोष्ठः कण्ठतालु ततः पूर्वमेव अहं वर्णानाम् उच्चारणविषये एव सामान्यरूपेण वदामि केषां वर्णानाम् उच्चारणं कुतः भवति यद् पाणिनीयव्याकरणानुसारम् अस्ति तदेव सामान्यरूपेण चर्चां कृत्वा अग्रे गच्छामः एव अकुह विसर्जनीयानां कण्ठः उच्चारणसम्पर्के स्वतन्त्रं वीडियो करोमि एव तत्र चिन्ता मा कुर्वन्तु एव अनन्तरमस्ति अकुह विसर्जनीयानां कण्ठः ईचु यशानां तालु ऋटु रसानां मूर्धा ऋतुलशानां दन्ताः उपमध्यनीयानां दन्तोष्ठौ न्यमगणानां नासिकाश्च एदौ तु कण्ठतालु औदौ तु कण्ठोष्ठं बकारस्य दन्तोष्ठं ब इति वर्णस्य उच्चारणस्थानं कुतः भवति इत्युक्ते दन्तोष्ठम् अतः सम्यक् विकल्पः सी विकल्पः एव भवति एव अनन्तरं जिह्वामूल्यस्य जिह्वामूलं नासिका अनुस्वारस्य एतत् भिन्नं भिन्नम् अस्ति एव अतः ज्ञातवन्तः एव वकारस्य उच्चारणस्थानं किम् अस्ति दन्तोष्ठम् इति उच्चारणसम्पर्के स्वतन्त्रं वीडियो एकं करोमि एव परवर्ती प्रश्नः अस्ति व वर्णस्य उच्चारणस्थानं किम् अत्यन्तसरलः प्रश्नः अस्ति व इति वर्णस्य उच्चारणस्थानं किम् अस्ति पुनः उच्चारणसन्दर्भात् एव प्रश्नः अस्ति एव समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव कण्ठः तालु कण्ठतालु अथवा नासिका अत्र समीचीनविकल्पः भवति अत्र समीचीनं विकल्पः न्यमगणानां नासिका न्य व ण न एतेषाम् उच्चारणस्थानं किम् अस्ति नासिका इति परवर्ती प्रश्नः अस्ति भाषा अधिग्रहणं भवति यदा अधिग्रहणम् इत्युक्ते स्वीकारं भवति भाषा अधिग्रहणं भवति यदा छात्रान् भाषा
नियमान् वयं पाठयामः, भाषायाः ये नियमाः सन्ति तान् यदि पाठयामः, छात्राय पुरस्कारदण्डः दद्मः, छात्राणां कृते वयं पुरस्कारं दद्मः, भवान् सम्यक् कार्यं करोति अथवा भवान् असम्यक् कार्यं करोति चिन्तयतु, दण्डम् अथवा पुरस्कारं दद्मः। छात्रः भाषायाः सम्पर्के आगच्छति, छात्रः यदि भाषायाः सम्पर्के आगच्छति तेन छात्रस्य भाषा अधिग्रहणं भवति वा, अथवा छात्र भाषां विशेष अवधानेन विना शिक्ष्यति, विशेषरूपेण ध्यानं दत्वा यदा छात्रः तां भाषां शिक्षाग्रहणं करोति तदा एव स उत्तम नाम भाषा अधिग्रहणं करोति। सम्यक् विकल्पं पश्यामः चेत् अत्र प्रथम द्वितीयविकल्पः तु न भवति एव, प्रथमविकल्पः अशुद्धमस्ति, द्वितीयविकल्पः अपि अशुद्धमस्ति। अतः सम्यक् विकल्पः अत्र भवति छात्रः भाषां विशेष अवधानेन विना एव पठ्यते, विषये तत्र ध्यानं न ददाति, तत्र व्याकरण इत्यादि विषये आरम्भं करोति, तस्य नाम अधिग्रहणं शीघ्रातिशीघ्रं भवति एव। परवर्ती प्रश्नः अस्ति भाषाया उत्पादिकी योग्यते स्तः, पूर्वमपि अभवत् पुनः अत्र रिपीट् अभवत् भाषणं लेखनम् इति। परवर्ती प्रश्नः अस्ति प्रथमं शिक्षकाणां विचार उत्तेजनं भवति, तदनु रूपरेखा सज्जीकुर्वन्ति, तदनु पाण्डुलेखं लिखन्ति, संशोधनं कुर्वन्ति, त्रुटिसंशोधनं कुर्वन्ति, तदा अन्तिमपाण्डुलेखं लिखन्ति। इयं पद्धतिः का कथ्यते? अत्र अधिकं भवन्तः न चिन्तयन्तु, अत्यन्तं सरला अस्ति एव। शिशूनां कृते वयं किं कार्यं दद्मः? प्रारम्भिकसमये चिन्तनानि दद्मः, अनन्तरं रूपरेखं दद्मः, द्वितीयं कार्यमस्ति प्रारम्भिकसमये विचारं, द्वितीयं रूपरेखं, तदनु पाण्डुलेखः दद्मः, अनन्तरं छात्रः पाण्डुलेखं लिखन्ति, द्वितीय रूपरेखं स्वीकृत्य पाण्डुलेखं लिखन्ति, अनन्तरं संशोधनं भवति, त्रुटिसंशोधनं भवति पुनः, अनन्तरम् अन्तिमं फैनल् यद् भवति तदेव लिखन्ति। एषा पद्धतिः किम् अस्ति? लेखनं प्रति प्रक्रिया उत्पागमः, लेखनं प्रति उत्पाद उपगमः, लेखनक्षमता विकासः, लेखन उपागमः। सी डी तु न भवितुम् अर्हति, सी एवं डी, यतोहि किमस्ति एतत् लेखनक्षमता विकासनिमित्तं एतत् सर्वं न आवश्यकं, लेखन उपागमनिमित्तमपि न आवश्यकं। सम्यक् विकल्पः किम् अस्ति? लेखनं प्रति क्षणमेकं, लेखनं प्रति प्रक्रिया उपागमः इति, प्रोसेस् अप्रोच्। लेखनं प्रति कथं लेखनीयं तदर्थमेव या प्रक्रिया अस्ति तदेव एतत् अस्ति एव। एकः लेखकः एवं लिखति एव। अहं ह्यः एव वार्तालापकाले ज्ञातवान्, यदा एकस्य चलच्चित्रस्य निर्माणं भवति, प्रारम्भिकसमये लेखकः एकं स्क्रिप्ट् लिखित्वा निर्देशकस्य कृते ददाति, निर्देशकः तम् एव स्क्रिप्ट् दृष्ट्वा एव किञ्चित् तत्र सामान्यरूपेण परिवर्त्य 15 जनानां कृते एव तदेव स्क्रिप्ट् एव ददाति। तत्र लैट् मेन् भवति, सौण्ड् मेन् भवति, निर्देशकः भवति, अभिनेतारः भवन्ति, सर्वे 15 नाम एकः गणः अस्ति, तेषां कृते ददाति एव। अनन्तरं ते सर्वे मिलित्वा किं कुर्वन्ति? तत्र किञ्चित् योजयन्ति, किञ्चित् कर्तयन्ति, अनन्तरं पुनः प्रतिलेपनं निर्देशकस्य कृते प्रदानं कुर्वन्ति, अनन्तरं चलच्चित्रस्य निर्माणम् आरम्भः भवति। कथनस्य अभिप्रायः अस्ति तथैव किम् अस्माकं लेखनं किं भवति? प्रारम्भिकसमये विचारयोजनं भवति, अनन्तरं किं भवति? तस्य रूपरेखं भवति, कदा किं लिखामः, अनन्तरं सज्जीकरणं भवति, पुनश्च तस्य रफ् मध्ये लेखनं भवति, तस्य संशोधनं भवति, त्रुटिसंशोधनं पुनः भवति, परवर्ती समये अन्तिमं फैनल् लेखा एव आगच्छति एव। अतः सम्यक् विकल्पः अत्र भवति प्रथमः विकल्पः एव। 19 प्रश्नः अस्ति व्याकरणानुवादविधेः अपरनाम अस्ति, व्याकरणानुवादविधेः अन्यनाम किम् अस्ति? भण्डारकरविधिः इति। अहं बहुवारम् एतस्मिन् विषये उक्तवान् एव, भण्डारकरविधिः व्याकरणानुवादविधिविषये, अतः अधिकं चर्चां न कुर्मः। परवर्ती प्रश्नः अस्ति तृतीयकक्षायाः विद्यार्थिनाम् अभ्यासपुस्तिका अवलोकनक्रमः भाषाशिक्षकेन काश्चन त्रुटयः चिन्तिताः अनुभूयन्ते। तृतीयकक्षायाः विद्यार्थिनाम् अभ्यासपुस्तिकायां यदा शिक्षकः अवलोकनं करोति तस्मिन् समये सः किं पश्यति? नाम तत्र केचन त्रुटयः सन्ति, त्रुटीनां सः एव पश्यति, तान् त्रुटिः एव सः पश्यति। इदानीं तस्य किं करणीयम्? एतदपि वयं पूर्वमेव चर्चां कृतवन्तः। तत्र सम्यक् विकल्पः अस्ति शिशूनां त्रुटयः स्वाभाविकः, तेषाम् तेषाम् अवबोधनस्य स्तरः एव द्योतकाश्च। अतः अयं विकल्पः शुद्धं भवति, तृतीयविकल्पः। मित्राणि एतदेव अद्यतन सत्रम् आसीत्, यत्र वयं 20 प्रश्नान् एव अत्र चर्चां कृतवन्तः। अत्र सम्यक् विकल्पः किम् अस्ति किं नास्ति एतेषु विषयेषु अपि चर्चा जाता। पुनः मिलामः आगामि सत्रे, तावत्पर्यन्तं विरमामि। इतोपि संस्कृत पेडागोजि विषये चर्चां कुर्मः। जयतु संस्कृतं, जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि, नमस्कारः।